मूकं करोति वाचालं पंगुं लंघयते गिरिं यत्कृपातमहं वंदे परमानंदमाधवं श्रुतिस्मृतिपुराणानां आलयं करुणालयं नमामि भगवत्पादं शंकरं लोकशंकरं। श्री गुरुभ्यो नमः। सर्वेषां नमस्कारः। भज गोविंदम् इत्यस्य प्रबन्धस्य पठनं वयं कुर्वन्तः स्मः। तत्र अद्य वयं षड्विंशं श्लोकं पठिष्यामः। कामं क्रोधं लोभं मोहं त्यक्त्वात्मानं भावय कोऽहम् आत्मज्ञानविहीना मूढा ते पच्यन्ते नरक निगूढाः। भज गोविंदं भज गोविंदं गोविंदं भज मूढमते गोविंदं भज मूढमते। अस्य श्लोकस्य तात्पर्यम् इत्थं भवति, कामक्रोधादि षट्कं परित्यज्य आत्मस्वरूपविचारं कुरु, आत्मज्ञानविहीनाः मूढाः नरके निगूढाः सन्तः तिष्ठन्ति, नरकं प्रविष्टाः भवन्ति, बहुविधैः नारकैः तापैः सन्तप्ताः ते व्यथन्ते। कामादि षट्क परित्यागेन एव मनःशान्तिः अधिगम्यते, ज्ञानादेव कैवल्यम् इति अस्मिन् श्लोके प्रतिपादयति शंकराचार्यः। वयं गीतायाम् अपि पठामः शृणुमः, आसुरी संपत् दैवी संपत् चैति, आसुरी संपत् निबन्धाय दैवी संपत् विमोक्षाय च। काम क्रोध लोभ मोहादयः आसुर प्रवृत्तयः, एते नरं संसारे दुःखे पापे निबध्नन्ति। कामातुरस्य जनस्य भयं लज्जा च विनश्यतः, क्रोधातुरस्य जनस्य श्रीः नश्यति, परपीडा फलचित्तविकारः क्रोधः उच्यते। गीताश्लोके एवं प्रोक्तं, एषः कामः एषः क्रोधः रजोगुणसमुद्भवः, महाशनः महापाप्मा एनं वैरिणं विद्धि इति। एकस्य वृक्षस्य काण्डद्वयमिव एतद्द्वयस्य मूलम् एकमेव रजोगुणः, अतः एव गीतायाम् एनं वैरिणं विद्धि इति एकवचने प्रोक्तं स्यात्। कामः महाशनः, महत् अशनं यस्य सः महाशनः, यावत्वा भोगः क्रियते अपर्याप्तम् इति एव मतिः कामिजनस्य भवति। यदा कामः प्रतिहतः अवरुद्धः तदा क्रोधरूपेण परिणतः सन् महापाप्मा, महत् पापं यस्मिन् सः महापाप्मा, परहिंसादिषु प्रवर्तयति क्रोधः मनुष्यम्। लोभः स्वकीयद्रव्यस्य अत्यागशीलता लोभः इति श्रीरामानुजाचार्यः गीताभाष्ये व्याख्याति। परस्य वित्तं स्वकीयं जायेत इति बुद्धिः अपि लुब्धस्य भवति। ईशावास्योपनिषदि अयं प्रथमो मन्त्रः एव मनुष्यं चेतयति, इदं जगत् सर्वं ईशेन व्याप्तं, तस्मात् प्राप्तेन तुष्टो भव, परस्य द्रव्ये लोभं मा कुरुष्व इति। अत्र तेन त्यक्तेन भुञ्जीथाः इत्यस्य भिन्नव्याख्यानानि कुर्वन्ति आचार्याः। प्रथमं व्याख्यानं तेन, तेन इति अत्र कारणतृतीया, तस्मात् अतः यदुपलभ्यं तद् उपभुङ्क्ष्व इति।
द्वितीयं व्याख्यानं तेन ईशेन ईशावास्यम् इति प्रथमपदमेव अस्ति किल तेन ईश्वरेण यत् प्रदत्तं त्यक्तं तेन प्रदत्तेन त्यक्तेन संतुष्टो भव इति तृतीयः अर्थः त्यक्तेन इति त्यागेन दानेन इति अर्थकरणम् अतः हे मनुष्य तस्मात् त्वं दानेन पुण्यार्जनं कुरु ततः प्राप्तेन सुखी भव इति मोहः अज्ञानं वा मोहाविष्टस्य विवेकः नश्यति अयथार्थज्ञानं मोहः उच्यते कृत्यं किम् अकृत्यं किम् इति विवेकं नाशयति मोहः यथा कश्चन शुनकः अस्थिनः दंशनं करोति तन्मुखादेव रक्तः स्रवति किन्तु शुनकः चिन्तयति यद् रक्तस्य आस्वादः अस्थितः प्राप्यमाणम् अस्ति इति मोहवशात् वयमपि करणीयं त्यजामः अकरणीयं यत्नेन कुर्मः उदाहरणार्थं ध्यानम् ध्यानार्थं वयम् उपविशामः किन्तु ध्यानं न सिद्ध्यति मनः वायुवेगेन सर्वत्र सञ्चरति कुत्रापि लग्नं न भवति इति दृष्ट्वा वयं ध्यानम् एव परित्यजामः अत्र कालयापनं निष्प्रयोजनम् इति उक्त्वा वयं दूरवाणीम् इण्टर्नेट् वा पश्यन्तः कालं यापयामः एषः कालः ध्यानं सम्यक् कर्तुं व्याप्यते चेत् कालक्रमेण मनसः एकाग्रता सम्पद्यते किन्तु मोहवशात् वयं विपरीतमेव आचरामः एषः मोहः मोहवशात् जनः सुखं दुःखं मन्यते दुःखं च सुखं मन्यते यथा कश्चन जनः तपोधनं जनं दृष्ट्वा अयं तु दुर्भाग्यशाली अस्य समीपे वित्तं नास्ति सुखानुभवः नास्ति इति चिन्तयति सः मोहः वेदमाता उपनिषत् तत्त्वबोधनाय अस्माकं स्वभावपरिष्काराय च मध्ये मध्ये कथाः वदति तद्द्वारा अस्माकं विवेकस्य उत्थापनं करोति कामः लोभः क्रोधः इति एतत्त्रयस्य च दकारत्रयस्य च सम्बन्धः कः इति निरूपयति एषा बृहदारण्यके विद्यमाना कथा किं तद्दकारत्रयं दाम्यत दत्त दयध्वम् इति कदाचित् त्रैलोक्यस्थाः देवाः मनुष्याः असुराः च ब्रह्माणम् उद्दिश्य ज्ञानं प्राप्तुमिच्छया तपः अकुर्वन् ब्रह्मदेवः देवानां समक्षम् आविर्भूय तान् अवदत् अहमेकम् उपदेशं ददामि एकं वर्णम् उच्चारयामि द इति भवन्तः किम् अवगच्छन्ति इति चिन्तयन्तु देवाः सन्तुष्टाः आम् अस्माभिः अवगतम् इति उक्त्वा प्रतिगताः तथैव मनुष्याणां पुरतः प्रादुर्भूय तदेव अवदत् ब्रह्मदेवः मनुष्याः अपि तत् किम् इति अवगत्य प्रतिगताः असुराः च अपि तथैव देवाः स्वर्गलोकस्थाः क्षुत् पिपासा जराबाधा वर्जिताः स्वभावतः भोगरताः अतः एव देवानां कृते उपदेशः आसीत् यूयं दाम्यत दमोगुणस्य वर्धनं कुरुत इति इन्द्रियसुखैकरताः मा भवत इति देवानां कृते उपदेशः मनुष्याः किम् अवगतवन्तः यूयं दत्त मनुष्याः स्वभावतः लुब्धाः दाने तेषां प्रवृत्तिः न भवति सञ्चये एव प्रवृत्तिः भवति अतः यूयं संविभजत दानं कुरुत इति उपदेशः असुराः किं ज्ञातवन्तः यूयं दयध्वम् असुराः स्वभावतः क्रूराः हिंस्रपराः अतः
यूयं प्राणिषु दयध्वम् इति असुरेभ्यः उपदेशः। एतेषां कामक्रोधादीनां मूलकारणं दुष्परिणामश्च कः इति पश्यामः। लोके वयं बहूनि कारणानि वदामः, किन्तु तत्सर्वं असंगतं भवति। विनाशकाले विपरीतबुद्धिः इति वदामः, परिस्थितिः कालः अननुकूलः इति वदामः, भाग्यं ललाटलिखिता रेखा इति वदामः, अदृश्या काचित् शक्तिः मां नुदति इति वदामः। किन्तु श्रीमद्भगवद्गीतायां श्रीकृष्णः तत्र मूलं कारणं किम् इति स्पष्टतया निरूपयति। गुणत्रयविभागयोगः इत्यत्र कामः क्रोधः लोभः च एते रजोगुणसमुद्भवाः। एते किं कुर्वन्ति? पुनः पुनः अनावश्यककर्मसु मनुष्यं बध्नन्ति। कामक्रोधलोभाः यथा रजोगुणसमुद्भवाः, मोहः तमोगुणसमुद्भवः। मोहः मनुष्यं प्रमादे बध्नाति। अनवधानवान् भवति मोहाविष्टः जनः, अजागरूकः भवति। महाभारते महात्मा विदुरः धृतराष्ट्रं प्रति कः दुर्गुणः किं नाशयति इति उपदिशति। प्रजागरपर्व इति उपपर्वणः नाम उद्योगपर्वणि अस्ति। तत्र विदुरमहात्मा वदति, जरा रूपं हरति, आशा धैर्यं हरति, मृत्युः प्राणान् हरति, असूया धर्मचर्यां हरति। असूया नाम गुणे अपि दोषदर्शनम्। सः दुर्गुणः धर्माचरणम् एव नाशयति। कामः ह्र्यं हरति, ह्रीः नाम लज्जा। अनार्यसेवा अधमजनस्य सेवा, वित्तं सदाचारवृत्तं हरति। क्रोधः श्रियं हरति, अभिमानः सर्वमेव हरति। तर्हि एतेभ्यः रक्षणोपायाः चिन्तनीयाः। यद्यपि वयं बहूनां परिहाराणां चिन्तनं पूर्वतनेषु श्लोकेषु कृतवन्तः। भगवत्स्मरणं, निस्वार्थसेवा, तपः, उपासना, वृद्धानां सेवा, सत्सङ्गादयः चर्चिताः। अस्मिन् सन्दर्भे सङ्ग्रहेण वयम् उपायचतुष्टयं चिन्तयामः। प्रथमः उपायः स्वभावपरिष्कारः, व्यवहारे विवेकिता च। पुनरपि विदुरनीतिं प्रति गच्छामः। तत्र महात्मा विदुरः वदति, दशजनाः धर्मं न जानन्ति। के ते दशजनाः? एतेभ्यः जनेभ्यः बुद्धिमान् दूरे तिष्ठेत् इति। मत्तः, प्रमत्तः, उन्मत्तः, श्रान्तः, क्रुद्धः, बुभुक्षितः, त्वरमाणः, लुब्धः, भीतः, कामी च, ते दशजनाः। अत्र अस्माभिः इतोपि श्लोकस्य अवलोकनं क्रियते चेत् विषयद्वयं वयम् अवगच्छामः। यदा अस्माकं सम्पर्के विद्यमानजनः कुपितः, त्वरमाणः, श्रान्तः वा स्यात्, तर्हि रजोगुणतमोगुणाभ्याम् अभिभूतः सन् सः तथा प्रवर्तते इति अवगत्य तेन सह वादं चर्चां वा न कुर्याम इति प्रथमः बिन्दुः। अपरः अपि विषयः अत्र, तथैव वयमपि श्रान्ताः, बुभुक्षिताः, कुपिताः स्याम अथवा कार्यत्वरायां भवेम, तर्हि तस्मिन् समये वादः महत्त्वपूर्णनिर्णयः वाग्दानं वा कदापि न करणीयम्। यतः सर्वदा सत्त्वगुणः भवति इति नैव वक्तुं शक्नुमः। गुणत्रयस्य सम्मिश्रणम् एव भवति मनुष्यशरीरे। यः गुणः प्रधानः भवति तथा आचरति मनुष्यः। गृहजनैः सह, कार्यक्षेत्रे, समाजे वा अन्यैस्सह व्यवहारसमये इष्टानिष्टं प्रवर्तते एव। किन्तु तस्मिन् सन्दर्भे
ते किं वदन्ति, कथम् आचरन्ति इत्यत्र उपेक्षाभावः वा तटस्थभावः वा वरम् तदस्माकं वशे अपि न भवति खलु। तदा मम मनसि के भावाः उद्गच्छन्ति, कीदृशविचाराः उद्भवन्ति इति आत्मविवेचनं बहु उपकरोति स्वभावपरिष्कारे। अपि च वाक्संयमः सर्वप्रधानः गुणः। परिष्कारः इत्यस्मिन् पुस्तके श्रीकृष्णशास्त्री महाभागः वदति, भवान् प्रतिदिनम् इतरजनैः सह सम्भाषणसमये परिशीलयतु, आत्मपरिष्कारं करोतु। कतिवारम् अहं मम इति पदप्रयोगं कृतवान् सम्भाषणसमये इति। इदं पुस्तकं संस्कृतभारत्या प्रकाशितं वर्तते। अन्य बहवः परिष्कार उपायाः च तत्र शास्त्रीवर्येण उच्यन्ते। निरन्तर अभ्यासेन स्वभावपरिष्कारः अवश्यं सम्भवति। अग्रिमबिन्दुः आहारशुद्धिः। आहारनियमः अपि रजस्तमोगुणयोः अपोहने अत्यन्तं प्रामुख्यताम् आवहति। अतिकटु, अतिलवणम्, अत्युष्णम्, अतितीक्ष्णम्, अतिरूक्षम्, दाहकरं च एवंविध भोजनसेवनेन कामक्रोधलोभादयः वर्धन्ते। एते आहाराः दुःखं, शोकं, व्याधिं च प्रयच्छन्ति। पर्युषितम् उच्छिष्टम् अन्नं तमोगुणवर्धकं भवति। सत्त्वगुणवर्धकं भोजनं यथाशक्ति सेवनीयम्। अग्रिमबिन्दुः तृतीयः आत्मविचारः। कोऽहं, कोऽहम् इति विचारः। श्रवणं सर्वप्रमुखं हेतुः अत्र। गुरुः अज्ञानं निवारयति, अज्ञाने निवृत्ते ज्ञानम् उदेति। ज्ञानं पापानां निर्धूननं करोति, निरसनं करोति इति श्रीकृष्णः वदति गीतायां। प्रायश्चित्तम् इति चतुर्थः बिन्दुः। विहितस्य अपराधस्य कृते बाधितस्य जनस्य सकाशात् क्षमाप्रार्थनम्। पुनः सर्वविधदुष्कृतानाम् अपनुत्यै भगवतः सन्निधौ कण्ठावरोधपूर्वकम् अश्रुपातपूर्वकम् क्षमायाचनम् कार्यम् इति आचार्याः उपदिशन्ति। स्वामी यामुनाचार्यः स्तोत्ररत्नम् इत्यस्मिन् ग्रन्थे वदति, हे भगवन्, अहम् एव सर्व असूयायाः प्रसवभूमिः इति। महान्तः यद्यपि निष्कल्मषाः, किन्तु तेषां विनयः कृपा च यत् ते अस्मभ्यं सत्पथं दर्शयन्ति। तद्विहाय दीपज्वालनं, जपः, प्रदक्षिणविधिः, दानं, व्रतादीनि अपि प्रायश्चित्तकर्माणि उच्यन्ते। आरम्भे कथायाम् अस्माभिः दृष्टं दमोदानदयागुणैः कामलोभक्रोधादिवैरिणां नाशः करणीयः इति। अतः हे मूढमते, त्यज कामक्रोधादीन्, कुरु विचारं कोऽहम् इति, भज गोविन्दम् इति आचार्याणाम् उपदेशः। तस्मै श्रीशङ्कराचार्याय नमः। नारदभक्तिसूत्रे वयं षड् सूत्रैः निबद्धं भक्तेभ्यः उपदेशः इति विषयं वयं पश्यन्तः स्मः। तत्र सूत्रद्वयम् अस्माभिः गतावसरे दृष्टम्। अद्य वयं ततोपि अग्रे सूत्रद्वयं पश्यामः। षट्सप्ततिः, सप्तसप्ततिः इति सूत्रसङ्ख्या भवति। भक्तिशास्त्राणि मननीयानि, तदुद्बोधककर्माणि करणीयानि, सुखदुःखेच्छालाभादित्यक्ते काले प्रतीक्ष्यमाणे क्षणार्धम् अपि व्यर्थम् न नेयम्। इदानीं प्रथमं सूत्रं पश्यामः। भक्तिशास्त्राणि मननीयानि, तदुद्बोधककर्माणि करणीयानि।
ये ग्रन्थाः भक्तिशास्त्रं बोधयन्ति ते अध्येतव्याः मन्तव्याः च यथा भागवतं नारायणीयं शिवपुराणं आळ्वार् नायन्मार् चरितम् इत्यादीनि अपि च यज्ञः उपासनं जपः आराधनं ध्यानं अर्चनं भगवन्नामस्मरणम् इति एतानि कर्माणि भक्तिभावम् उद्बोधयन्ति तानि नित्यं करणीयानि अत्र आलस्यं नैव कार्यम् इति सुखदुःखइच्छालाभादि त्यक्ते काले प्रतीक्ष्यमाणे क्षणार्धमपि व्यर्थं न नेयम् श्री शंकराचार्यः वदति किल बालस्तावत् क्रीडासक्तः तरुणस्तावत् तरुणीसक्तः वृद्धस्तावत् चिन्तासक्तः पारे ब्रह्मणि कोऽपि न सक्तः इति जीवनस्य प्रभूतः कालः सुखं दुःखं इच्छा निराशा लाभः हानिः इत्यादीनाम् अनुभवे एव कालः नीतः भवति एतदतिरिच्य यः कालः शिष्टः सः अत्यल्पः इति वयं जानीमः अपि च छाया इव अभिवर्तते मृत्युः अतः क्षणार्धमपि व्यर्थं मा नयतु इति अत्र नारदमहर्षेः उपदेशः तस्मै श्रीनारदमहर्षये नमः अग्रिम अवसरे पुनरपि एकं श्लोकं भक्तिसूत्राणि च पठिष्यामः कामं क्रोधं लोभं मोहं त्यक्त्वात्मानं भावय कोऽहम् आत्मज्ञानविहीना मूढा ते पच्यन्ते नरकनिगूढाः भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते गोविन्दं भज मूढमते